हरि ओम ॐ नमस्ते गणपतये त्वमेव प्रत्यक्ष तत्त्वमसि त्वमेव केवलं करतासि त्वमेव केवलं धरतासि त्वमेव केवलं हरतासि त्वमेव सर्वं कलविदं ब्रह्मासि तारामवधूतारामवधातार आवानुजानमय शिष्याम पश्चातात् पुरस्तात् अभूतरातात् दक्षिणादात् वजूधरातात् वधरातात् शरवधू मां पाहि पाहि समन्दातो त्वं वाङ्मया चिन्मया त्वं सच्चिदानन्दुते असि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्यो जायते सर्वं जगदिदं तत्योतिष्ठति सर्वं जगदिदं तैलयमीष्यति सर्वं जगदिदं तयि प्रत्येति त्वं भूमिरापो नलो निलो नवः त्वं चत्वारि वाग्वदानि त्वं गुणत्रयातीता त्वं देहत्रयातीता त्वं कालत्रयातीता त्वं मूलाधार तृतीयात्मिका त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं